ऊर्जा साक्षरता प्रशिक्षणे 6 क्रमांके मॉड्यूल मध्ये पुनस्वागतम्। ऊर्जा साक्षरतायाः समग्रं प्रशिक्षणम् ऊर्जा कुत्र उत्पद्यते, कथम् उपभुज्यते, पर्यावरणस्य उपरि तस्याः प्रभावः कः, विकल्पाः के सन्ति इति ज्ञातुम् अस्ति। अस्मिन् मॉड्यूल मध्ये शीर्षिकोक्तरीत्या अहं भवद्भिः सह वायुमण्डलपरिवर्तनस्य विषये वार्तालापं कर्तुमिच्छामि, तथा शीर्षकं वायुमण्डलं परिवर्तितम् इत्यस्ति। अतः पूर्वस्मिन् मॉड्यूल मध्ये वयम् अंगारपदचिह्नस्य विषये चर्चां कृतवन्तः। भवतः स्वस्य ऊर्जायाः उपभोगः कियत्, स्वस्य अंगारपदचिह्नं कियत् इति मापनं कृतवन्तः। वायुमण्डलपरिवर्तनस्य कृते भवन्तः कियत् योगदानं ददति इति भवन्तः अवगच्छन्तु इति उद्देश्यं कृत्वा एतत् आकलनं कृतम् आसीत्। तथा च वायुमण्डलपरिवर्तनं वैश्विक समस्या अस्ति। प्रत्येकः मानवः यः अधुना अस्मिन् ग्रहे निवसति, यः कस्यापि वा अन्यस्य वा ऊर्जायाः उपभोगं करोति, सः वायुमण्डलपरिवर्तनस्य योगदानं ददाति। तथा वायुमण्डलस्य परिवर्तनात् पूर्वं यद्यपि परिवर्तनं पूर्वमेव अभवत्, अवधारणां स्थिरं कुर्मः। किमर्थं वदामि यत् वायुमण्डलं परिवर्तितम् इति? साधु मम विषयं विस्मरन्तु। किं मन्यसे? किं भवन्तः मन्यन्ते यत् वायुमण्डलं परिवर्तितम् अस्ति? किं भवन्तः मन्यन्ते यत् अस्माकं नियमितजलवायुषु किमपि सामान्यं नास्ति, यत् पूर्वं तत्र आसीत्, अथवा नियमितवायुप्रकारः यत् पूर्वम् आसीत्? शिशिरऋतुः परिवर्तितः अस्ति वा? शिशिरः पुनः समानः नास्ति। वर्षाकालः परिवर्तितः अस्ति वा? न पुनः समानं। वर्षा वा मान्सून् प्रकारः वा परिवर्तितः अस्ति वा? ग्रीष्मकालस्य स्वरूपं परिवर्तितम् अस्ति। तत्र उष्णतरङ्गाः, जलपुराः च सन्ति। सर्वविधं भवति। किं मन्यसे? भवन्तः सहमताः वा? आम्, अस्माकं सर्वेषां स्वजीवने तदेव अनुभूतम्। भवान् वृद्धो वा युवा वा इति न कृत्वा वयं जानीमः यत् परिवर्तनं भवति। ऋतुश्च अतीव शीघ्रं परिवर्तते। वायुमण्डलम् अतीव शीघ्रं परिवर्तमानमस्ति। सत्यम्। अतः वायुमण्डलं परिवर्तितम् अस्ति। अधुना यावत् जीवाश्म इन्धनस्य अर्थात् पेट्रोल, अंगारयोः अनिलस्य च उपयोगेन अंगाराम्लवायोः उत्सर्जनं कथं जातम् इति वयं ज्ञातवन्तः। यदा वयं पेट्रोल, अंगारम्, अनिलं च उपयुञ्ज्महे, तदा तस्य परिणामेन अंगाराम्लवायोः उत्सर्जनं भवति। कियत् परिणामः भवति तदपि अस्माभिः दृष्टः। भवता स्वस्य अंगारस्य पदचिह्नस्य परिमाणं कथं करणीयम् इति ज्ञातम्। परन्तु अधुना किञ्चित् अधिकं विस्तरेण पश्यामः। किमर्थं ज्ञातुं महत्त्वपूर्णम् अस्माकम् अंगाराम्लवायोः उत्सर्जनं कियत् अस्ति। साधु, पृथिवीग्रहे अस्माकं वायुमण्डले पूर्वमेव अंगाराम्लवायुः आसीत्। परन्तु अंगाराम्लवायोः गतसहस्रवर्षस्य अभिलेखस्य एतत् आलेखं पश्यन्तु। विगतसहस्रवर्षेषु सहस्रतः 200-सहस्रतः 400-सहस्रतः 600-सहस्रपर्यन्तम् 800-सहस्रपर्यन्तं वायुमण्डले अंगाराम्लवायोः परिमाणं नित्यम् आसीत् किल? किं भवन्तः तलरेखातः द्रष्टुं शक्नुवन्ति यत्र सर्वं नित्यं वर्तते? यद्यपि मनुष्याः आसन्, वस्तूनि आसन्, तथापि सर्वं नित्यम् आसीत्। परन्तु विगत 50-शतवर्षेषु, विशेषतः विगत 50 वर्षेषु किम् अभवत्? वयम् औद्योगिकक्रान्तिमार्गेण गतवन्तः। औद्योगिकक्रान्तेः फलस्वरूपं वयम् अंगारस्य, पेट्रोल, डीजल इत्यादीनाम् अधिकाधिकम् उपयोगम् आरब्धवन्तः। मया पूर्वस्मिन् मॉड्यूल मध्ये दर्शितं यत् अंगारः, पेट्रोल, डीजल च अंगारनिर्मितम् इन्धनम् अस्ति। अतः यदा वयम् अंगारं, पेट्रोल, डीजल, अनिलं च दहामः, तदा तस्य परिणामेन अंगाराम्लवायोः उत्सर्जनं भवति। अंगाराम्लवायुः कुत्र गच्छति? वायुमण्डलं गच्छति, तत्रैव तिष्ठति। एकदा अंगाराम्लवायुः उत्सर्जितः, तदा सः 200, 300, 400 वर्षाणि यावत् तत्र तिष्ठति। अत एव च मया पूर्वम् उक्तं यत् ऊर्जायाः दुरुपयोगः, ऊर्जायाः अतिप्रयोगः अपराधात् न्यूनः नास्ति। किमर्थं? यतः अंगाराम्लवायोः उत्सर्जनस्य उत्तरदायित्वं भवतः एव। तत्र 200, 300, 400 वर्षाणि यावत् भविष्यति। भवतः बालकाः, तेषां बालकाः च, तेषां बालकाः च सर्वान् परिणामान् भोक्तुम् अर्हन्ति। अतः एसी इत्यस्य उपयोगात् भवतः 1 घण्टायाः सौख्यम् अन्यस्य कृते 300 वर्षाणाम् असौख्यम् अस्ति। विद्युत् प्रयोगेन उष्णजलेन भवतः एकं स्नानम् अन्यस्य कृते शतशः वर्षाणि यावत् दुःखकारणं भवति।
तथापि अतः गतेषु 50 वर्षेषु किं जातम्? वायुमण्डले अंगाराम्लवायोः सांद्रता वर्धमाना अस्ति तथा च वयम् अधिकाधिकम् अंगारं स्थापयामः, अतः अधुना वायुमण्डले अधिकाधिक अंगाराम्लवायुः अस्ति। वायुमण्डले 47% अतिरिक्तम् अंगाराम्लवायुः अस्ति तथा च दक्षिणपार्श्वे अयम् आलेखः अस्ति। भवान् पश्यति यत् वायुमण्डले CO2 कियत् शीघ्रं वर्धते किं च भवति। CO2 एकः हरितगृहवायुः अस्ति, तस्य परिणामेन वैश्विकतापः भवति। अस्तु, किं भवन्तः जानन्ति यत् वयम् अस्माकं वायुमण्डले प्रत्येकं सेकेण्ड् कियत् अंगाराम्लवायुं स्थापयामः इति? अहं मन्ये भवतः विचित्रे वा विचित्रतमे वा स्वप्ने अपि भवन्तः कल्पयितुं न शक्नुवन्ति यत् वयं प्रत्येकं सेकेण्ड् काले कियत् अंगाराम्लवायुं स्थापयामः इति। वायुमण्डले प्रायः 13 लक्ष किलोग्राम् अंगाराम्लवायुः प्रत्येकं सेकेण्ड् मध्ये स्थापितं भवति। किम् अस्य अर्थः? यावदहं वाक्यं वक्तुम् आरभे वाक्यञ्च समाप्तं करोमि तावत् वयं प्रायः 1 कोटि किलोग्राम् अंगाराम्लवायुम् उत्सर्जितवन्तः स्यात्। अहो देवा, सत्यं वा? प्रत्येकं सेकेण्ड् वयं वायुमण्डले एतावत् CO2 स्थापयामः इति केवलं चिन्तनं माम् आतुरं करोति। अहं भवतः विषये न जानामि, भवतः किं मतम्? वयं वस्तुतः एतावत् उत्सर्जनं कुर्मः इति वस्तुतः माम् अस्वस्थं करोति। अतः अंगारोत्सर्जनस्य कारणेन किं भवति? यथा मया उक्तं हरितगृहवायुः अंगाराम्लवायुः इति, अतः तस्य परिणामेन वैश्विकतापः वर्धते, वायुमण्डलपरिवर्तनं च भवति। किम्? एषः अतीव सरलः सम्बन्धः अस्ति। कियत् वैश्विकतापनं जातम्? शताब्दशतानि यावत् वायुमण्डलस्य तापमानं पृथिव्याः कृते नित्यम् आसीत्। पृथिव्याः तलस्य माध्यं तापमानं नित्यम् आसीत्, परन्तु अस्माकम् औद्योगिकीकरणानन्तरं 1850 तमे वर्षे तापमानं वर्धयितुम् आरब्धम् अस्ति। तथा च भवान् अस्मात् आलेखात् द्रष्टुं शक्नोति यत् 2020 तमे वर्षे यावत् तत् गतवर्षे आसीत्। वैश्विक माध्यतापमानम् औद्योगिकयुगपूर्वस्य तापमानात् प्रायः 1.1 डिग्री सेण्टिग्रेड् अधिकम् आसीत्। 2040 तमे वर्षे वैश्विकतापमानं प्रायः 1.5 डिग्री सेण्टिग्रेड् यावत् भविष्यति इति अनुमानम् अस्ति। कदाचित् इदं बहु पूर्वम् अपि प्राप्तुं शक्नोति। जनाः आगामिषु 8 वर्षेषु वा 10 वर्षेषु वा अनुमानयन्ति, न तु 2040 तमवर्षपर्यन्तम्। 2030 तमवर्षपर्यन्तं वयं 0.5 सेण्टिग्रेड् अपि प्राप्तुं शक्नुमः। अहं भवन्तं दर्शयामि, एषः समयसीमायाः उच्चतरः पक्षः। अतः वैश्विकतापमानं वर्धमानं तस्य फलस्वरूपं किं भवति? वायुमण्डलं परिवर्तमानम् अस्ति, सर्वे ऋतवः परिवर्तन्ते, सर्वविधाः घटनाः भविष्यन्ति। अतः अस्माभिः पूर्वमेव अनुभवितस्य वैश्विकतापस्य कारणेन वायुमण्डलं परिवर्तमानम् अस्ति। वायुमण्डलपरिवर्तनं जातम् इति काः घटनाः वदन्ति? अधुना अस्माकं जीवने बहवः घटनाः अवलोकयितुं शक्नुमः। अत्र हिमशैलस्य द्रवणस्य परिमाणं वर्धमानं, जञ्जावातस्य आवृत्तिः वर्धमाना, वनाग्निः वर्धमानः, तापतरङ्गाः वर्धमानाः, जलप्लावनस्य वर्धनं, समुद्रतलस्य वर्धनं च भवति। एते सर्वे उत्तरदायिनः भवन्ति। एते सर्वे वायुमण्डलपरिवर्तनं दर्शयन्ति। वायुमण्डलं कथं परिवर्तते इति दर्शयन्ति कानिचन उदाहरणानि गृह्णीमः। यथा हिमशैलाः द्रवन्ति, अत्र अतीव प्रसिद्धा घटना अस्ति। एतत् हिमशैलम् ओक्जोकुर् ग्लेशियर् यत् 1980 तमे वर्षे आसीत्, 2019 तमवर्षेण सह तुलनां कुर्वन्तात् चित्रात् द्रष्टुं शक्नुवन्ति यत् तत् सर्वथा अन्तर्धानं जातम् इति। भवन्तः जानन्ति, वस्तुतः यदि भवन्तः तस्मिन् बिन्दौ तत्र गच्छन्ति तर्हि तत्र हिमशैलस्य गभीरतां सूचयति, दर्शयति च। भवन्तः कल्पयितुं शक्नुवन्ति, स च न केवलम् एकः हिमशैलः। अत्र बहवः हिमशैलाः सन्ति ये पूर्वमेव मृताः अथवा म्रियन्तः सन्ति। अहं भवद्भ्यः एकस्य जञ्जावातस्य वीडियो दर्शयिष्यामि। भवन्तः जानन्ति, एडा तत् अतीव अद्यतने एव 26 आगस्ट् 2021 दिनाङ्के अमेरिका देशस्य लूसियाना नगरे प्रादुर्भूतम्। यदा एतत् घटितं तदा जञ्जावातः द्वितीयवर्गस्य आसीत्। अत्यल्पसमये 2 घण्टासु चतुर्थवर्गः अभवत्, यत् जञ्जावातस्य अतीव भयङ्करः स्तरः अस्ति। इदं वीडियो भवन्तं दर्शयिष्यति यत् सः वायुवेगः किम् आसीत्। 230 km/h वायुवेगः आसीत्। केवलं तस्य स्तरस्य जञ्जावातस्य अर्थः किम् इति भावयन्तु।
हन्ता अन्यत् किं जातम्? वनाग्नयः वर्तन्ते। अधुना 2021 तमवर्षस्य अगस्ट् मासे इटली, ग्रीस्, टर्की, रूस् देशेषु वनेषु अग्निः अभवत्। इटली देशे 48.8 डिग्री सेंटिग्रेड इति तापमानं जातम् अस्ति। तथा रूस् देशे प्रायः 15-17 मिलियन् हेक्टेर् यावत् वनानि दग्धानि इति अनुमानितम्। तथा च यदा वनं दहति तदा अन्यत् सर्वम् अपि भवति। बहवः पशवः अपि जीविताः दह्यन्ते, कीटाः अपि जीविताः दह्यन्ते, पर्यावरणव्यवस्थायाः क्षतिः भवति। परन्तु अधुना वयं द्रष्टुं शक्नुमः यत् अधिकाधिकाः वनाग्नयः भवन्ति। किमन्यत्? तत्र तापतरङ्गाः वर्धमानाः सन्ति। केनडा देशे हीट् डोम् इति प्रभावः आसीत्, यस्य परिणामेन 49.6 डिग्री सेंटिग्रेड तापमानं जातं केनडा देशस्य एकस्मिन् नगरे। किं भवन्तः विश्वासं कर्तुं शक्नुवन्ति? एकं शीतं स्थानं 49.6 डिग्री सेंटिग्रेड 900 जनाः मृताः। तत्र वर्धमानतीव्रतायुक्ताः जलप्लावनाः अभवन्। इदं बिम्बं यत् भवन्तः पश्यन्ति तत् युद्धस्य बिम्बं नास्ति। जर्मनी सदृशस्य अतीव सुव्यवस्थितस्य देशस्य जलप्लावनस्य प्रतिबिम्बम् अस्ति। किं भवन्तः कल्पयितुं शक्नुवन्ति वा? जलप्रलयस्य परिणामं पश्चिम यूरोप देशे शतशः जनाः मृताः। यदा एतत् 15 जुलै दिनाङ्के अभवत् 2021 तमे वर्षे भारतस्य मध्यप्रदेशराज्ये अगस्ट् मासस्य तृतीये दिने प्रायः 25,200 ग्रामाः प्रचण्डजलप्रलयेन प्रभाविताः अभवन्। 25,200 ग्रामाः। कल्पयतु यत् जलप्लावनस्य विशालता कीदृशी आसीत्। 2 लक्ष जनानां गृहात् निष्कासनं कर्तव्यम् आसीत्। अपि जपान् देशे कोटि जनाः 20 लक्ष जनाः निष्कासिताः। अतः अधिकानि जलप्लावनानि सन्ति ये भवन्ति। समुद्रस्य स्तरः वर्धमानः अस्ति। किं भवन्तः विश्वासं कर्तुं शक्नुवन्ति? प्रतिवर्षं समुद्रतलस्य वर्धमानस्य परिमाणं 3.3 मिलिमीटर् अस्ति। 3.3 मिलिमीटर् अत्यल्पं ध्वनितुं शक्नोति, परन्तु समुद्रः एव वयं वदामः समुद्रः जलस्य अनन्ततलम् इति गण्यते, परन्तु समुद्रजलस्तरः एव वर्धमानः अस्ति। कल्पयतु यत् नगरेषु देशेषु च किं भविष्यति। तटीयक्षेत्रस्य समीपे केचन अत्यन्तं निम्नस्थानानि सन्ति यत्र समुद्रः पूर्वमेव प्रविशति। एतानि सर्वाणि वायुमण्डलस्य परिवर्तनस्य कारणेन भवन्ति। भवद्भ्यः सर्वेभ्यः अभिनन्दनं, यतोहि भवद्भिः सर्वैः एतेषु सर्वेषु भयानक घटनासु योगदानं कृतं यत् अस्मिन् ग्रहे जायते। समुद्रतलस्य कः प्रभावः भवति? अत्र जकार्ता इति एकं नगरम् अस्ति यत् इंडोनेशिया देशस्य राजधानी अस्ति। तत् मग्ननगरम् इति कथ्यते। भवन्तः जानन्ति मग्ननगरं किमर्थं? यतः समुद्रस्य स्तरः द्रुतगतिना वर्धते। समुद्रपृष्ठस्य समुद्रतलस्य जलस्य च अन्तः अतीव समीपे अस्ति। तथा च इंडोनेशिया देशस्य सर्वकारेण सम्पूर्णां राजधानीम् अन्यस्मिन् स्थाने स्थानान्तरयितुं योजना कृता अस्ति। तस्य व्ययं कल्पयन्तु। वायुमण्डल शुद्धिविषये वदामः चेत् जनाः एतत् महत् व्ययम् अस्ति इति वदन्ति, परन्तु वायुमण्डलपरिवर्तनेन, जलप्लावनेन, उष्णतरङ्गैः, समुद्रतलवर्धनेन सर्वविधवस्तूनि च यत् क्षतिम् अनुभविष्यन्ति तस्य व्ययं पश्यन्तु। अमेज़ान् प्रदेशे महती मात्रायां वनाग्निप्रकोपः मया पूर्वमेव उक्तः अतीव प्रसिद्धः। ऑस्ट्रेलिया देशे, रूस् देशे, अमेरिका देशे, सर्वत्र अपि च साइबेरिया देशे वनाग्नयः सन्ति। अविश्वसनीयं किल? अस्तु, वायुमण्डलपरिवर्तनस्य कारणात् किं घटितम्? आवृत्तिः, तीव्रता च एतेषां सर्वेषाम् आपदानां तीव्रता च वर्धिता अस्ति। तच्च अतीव स्पष्टम्। तस्य आवृत्तिं पश्यन्तु। झञ्झावातस्य कारणेन घटिताः घटनाः 1980 तमदशकात् पूर्वं प्रायः 74,100 घटनाः भवन्ति स्म। 2020 तमे वर्षे 400 घटनाः यावत् वर्धिताः। 1980 तमे वर्षे अस्मिन् ग्रहे प्रायः 88 प्रमुखाः जलप्रलयाः अभवन्। 2020 तमे वर्षे 50,400 प्रमुखजलप्रलयघटनाः यावत् वर्धिताः। 50,400। अत एतेषां घटनानाम् आवृत्तिवृद्धिं पश्यन्तु। 1980 तमे दशके पूर्वं वनाग्निः तत्र आसीत्, परन्तु प्रायः 39 घटनाः अभिलेखिताः, परन्तु 2020 तमे वर्षे 100तः अधिकाः वनाग्निघटनाः। अतः वायुमण्डलपरिवर्तनस्य प्रभावस्य तीव्रता, आवृत्तिः च भवति, तथा च सा दृश्यते, तथा च वयं सर्वे तस्य अनुभवं कर्तुं शक्नुमः। वयं सर्वे तस्मिन् योगदानं दत्तवन्तः, वयं तस्य उत्तरदायिनः स्मः, वयं तस्य अपराधिनः स्मः च।
वयं सर्वे तस्य अपराधिनः स्मः, परन्तु भविष्ये किं भविष्यति इति कल्पयतु। इदम् अधुना अधिकानि वनाग्नयः भविष्यन्ति, अधिकानि जलप्लावनानि, एतस्मात् अधिकानि किं भविष्यति यदि ग्रहः उष्णतरः च भवति तर्हि किं भविष्यति। अस्तु, जलवायुवैज्ञानिकाः इच्छन्ति यत् अस्माभिः वैश्विकतापमानं 0.5 सेण्टिग्रेड् यावत् सीमितं करणीयम्, यदि न 2 डिग्री सेण्टिग्रेड् यावत्। 0.5 सेण्टिग्रेड् मया पूर्वमेव दर्शितं यत् ग्रहः पूर्वमेव 1.1 डिग्री सेण्टिग्रेड् उष्णतरः अस्ति। कियत् अन्तरम् अवशिष्टम् अस्ति? 1.5 डिग्री सेण्टिग्रेड् तापनार्थं 0.4 डिग्री सेण्टिग्रेड्। अस्माकं केवलं 0.4 डिग्री अवशिष्टम् अस्ति। तथा च वायुमण्डलवैज्ञानिकाः अस्मान् तत् किमर्थं वदन्ति? यतः एकदा वयम् एतत् 0.5 सेण्टिग्रेड् अथवा अधिकतमं 2 डिग्री सेण्टिग्रेड् उत्तरणं कुर्मः, पर्यावरणव्यवस्थायाः विविधानि तत्त्वानि अपरिवर्तनीयानि भवितुम् आरभन्ते। वायुमण्डलपरिवर्तनम् अपरिवर्तनीयं भविष्यति, पुनः सामान्यं न भविष्यति। यद्यपि वयम् अस्मिन् ग्रहे बहु क्रियाकलापान् कुर्मः, अतः च बुद्धिः अस्मिन् तथ्ये अस्ति यत् अस्माभिः वैश्विकतापमानम् आदर्शरूपेण 0.5 सेण्टिग्रेड् अन्तरे एव सीमितं कर्तव्यं, यदि न तु 2 डिग्री सेण्टिग्रेड् अन्तरे। ततः परं यथा मया उक्तं 0.5तः 2 सेण्टिग्रेड् पर्यन्तं प्रकृतेः विविधानि तत्त्वानि वायुमण्डलम् अपरिवर्तनीयं भवितुम् आरभेत, तथा च वयं तत् सम्यक् कर्तुं वा सामान्यं कर्तुं वा न शक्नुमः। अतः एव वैश्विकतापस्य सीमां स्थापयितुं महत्त्वपूर्णमस्ति आदर्शतः 0.5 सेण्टिग्रेड् अङ्कं गन्तुम्। एतान् सर्वान् सन्देशान् कः वदति? एतानि IPCC इत्यस्य अत्यन्तं प्रामाणिकानि प्रतिवेदनानि सन्ति। IPCC इत्युक्ते इंटर् गवर्नमेण्टल् पैनल ऑन क्लाइमेट चेंज इत्यर्थः। अत्र 80-100 देशाः सन्ति ये IPCC इत्यस्य सदस्यराज्याः सन्ति, तथा च सहस्राधिकवैज्ञानिकाः सन्ति ये न केवलं स्वकीयं शोधं कुर्वन्ति, अपि तु ते सर्वेषां प्रकाशितसंशोधनानाम् अपि विश्लेषणं कुर्वन्ति, येन ते भवद्भ्यः निष्पक्षदत्तांशं बहिः आनेतुं शक्नुवन्ति। एतानि च प्रतिवेदनानि अत्र दर्शितानि। ए ग्लोबल वार्मिंग ऑफ 1.5 डिग्री सेण्टिग्रेड् एषा प्रतिवेदना 2018 तमे वर्षे आगता, तथा च क्लाइमेट चेंज ऑफ 2021 फिजिकल साइंस बेसिस एषा प्रतिवेदना 2021 तमे वर्षे आगता। एतानि वदन्ति वायुमण्डलं कियत् परिवर्तितम् अस्ति, किमर्थं परिवर्तनं जातं, तस्य का सीमा, किमर्थं प्रबलं सद्यः च कार्यं कर्तव्यं, वायुमण्डलपरिवर्तनं कियत् शीघ्रं जायते, कियत् समयः अवशिष्टः इति महत्त्वपूर्णतया प्रदर्शयितुम् एकः उपायः वायुमण्डलघटिका इति कथ्यते। वायुमण्डले अङ्गाराम्लवायोः परिणामस्य वैश्विकतापस्य च सम्बन्धः अस्ति, अतः सः रेखीय सम्बन्धः अस्ति, अस्तु वा? अतः वर्धमान अनुमानस्य अनुसारं वैश्विकतापस्य 0.5 सेण्टिग्रेड् पर्यन्तं वयं यत् शीघ्रं प्राप्तुं शक्नुमः तत् एषा घटिका अस्ति, या वायुमण्डलघटिका अस्ति। अस्याः घटिकायाः अनुसारं 7 वर्षाणि 75 दिवसाः च 20 सेप्टेम्बर् 2021 दिनाङ्कात् अवशिष्टाः सन्ति। 7 वर्षाणि 75 दिवसाः च। एतत् कियत् पूर्वं वयं वैश्विकतापस्य 0.5 सेण्टिग्रेड् पर्यन्तं स्पर्शं कर्तुं शक्नुमः, तथा च यथा मया उक्तं वैश्विकतापस्य 0.5 सेण्टिग्रेड् पर्यन्तम् आकस्मिकम् आपत् न भविष्यति, न, परन्तु किं भविष्यति? तदनन्तरं वायुमण्डलम् अपरिवर्तनीयं भवितुम् आरभेत। तदनन्तरं वायुमण्डलस्य विविधानि तत्त्वानि अपरिवर्तनीयानि भवितुम् आरभन्ते। अतः एव च अतीव महत्त्वपूर्णम् अस्माभिः सर्वे आदर्शरूपेण वैश्विकतापनं 0.5 सेण्टिग्रेड् अधः यावत् सीमितं कर्तुं प्रयत्नाः करणीयाः। अवशिष्टः समयः अतीव अल्पः अस्ति। साधु तत्सर्वं वायुमण्डलस्य परिवर्तनस्य विषये एव अस्ति, तथा च वायुमण्डलस्य परिवर्तनं जातम्। अधुना वायुमण्डलं परिवर्तितम् इति ज्ञात्वा भवतः मनसि किम् आगच्छति? भवन्तः तस्य विषये उत्तमम् अनुभवन्ति वा, अथवा भवतः तस्य विषये दुःखं भवति वा? साधु अद्यत्वे एतत् एव अस्ति। मम कार्यं भवन्तं ज्ञापयितुम् आसीत् यत् स्थितिः कियत् दुर्गता अस्ति इति। यत् वायुमण्डलपरिवर्तनं जातं तस्य उत्तरदायिनः वयं स्मः, अपराधिनः वयं स्मः। तथा च सर्वाणि कार्याणि यत् अस्माभिः अधिकाधिकाम् ऊर्जाम् उपयुज्य अस्माकं मार्गे कृतानि, अस्माकं भविष्यत्सन्ततिः तस्य मूल्यं दास्यति। क्षितेः दृष्ट्या वायुमण्डलपरिवर्तनेन इदं कारणम् अस्ति इति। वायुमण्डलपरिवर्तनेन अस्माकं जीवने, अस्माकं भविष्यस्य सन्ततेः जीवने ये विघटनाः भविष्यन्ति इति दृष्ट्या
आधुनिकमनुष्याणां सा दुःखदा कथा, सा विकासस्य दुःखदा कथा। पर्यावरणक्षतिं कृत्वा आर्थिकविकासे अस्माकं एकैकस्य ध्यानस्य सा दुःखदा कथा अस्ति। अस्माकं नदीनां पर्यावरणस्य तन्त्रस्य क्षतिव्ययेन, अस्माकं वनस्य वायोः अस्माकं पर्यावरणतन्त्रस्य क्षतिव्ययेन सर्वे प्राकृतिकानि तत्त्वानि, वायुः वा जलं वा नदी वा वनं वा मृत्तिका वा, सर्वाणि प्राकृतिकानि तत्त्वानि अवनयनशीलानि सन्ति, अथवा अहम् अवनतिं वदामि। न किञ्चिदेकं प्राकृतिकतत्त्वम् अस्ति यत् इदानीं सदृशम् अस्ति यत् शतवर्षैः पूर्वमासीत्। अस्माभिः तस्य महती क्षतिः कृता अस्ति, अतः वयं तदर्थं भृशं दातुं गच्छामः। अहं जनान् पृच्छामि, भवतः जीवने किं महत्त्वपूर्णं वस्तु अस्ति? भवतः जीवने सर्वाधिकं महत्त्वपूर्णं वस्तु। जनाः च वदन्ति धनं सर्वाधिकं महत्त्वपूर्णम् अस्ति, उद्योगः सर्वाधिकः महत्त्वपूर्णः अस्ति, परिवारः सर्वाधिकः महत्त्वपूर्णः अस्ति, बालकाः सर्वाधिकः महत्त्वपूर्णाः सन्ति। अहं तान् वदामि, एकं निमेषं यावत् नासिकां पिदधातु, तथा च भवन्तः अवगमिष्यन्ति यत् वायुः भवतः कृते सर्वाधिकः महत्त्वपूर्णः अस्ति इति। निमिषादधिकं वायुं विना जीवितुं न शक्नुवन्ति भवन्तः। भवतः कृते जलं बहु महत्त्वपूर्णम् अस्ति। 3-4 वा दिवसात् अभ्यधिकं जलपानं विना जीवितुं न शक्नुवन्ति। भवद्भ्यः मृत्तिका अतीव महत्त्वपूर्णा अस्ति। अन्नं नास्ति चेत् न जीवितुं शक्नुवन्ति। भवतः कृते नद्यः अतीव महत्त्वपूर्णाः सन्ति। वनम् अतीव महत्त्वपूर्णं, यतः वनानि अङ्गाराम्लवायोः सिङ्क् इति कथ्यन्ते। ते अस्माकं ग्रहस्य श्वासकोशाः सन्ति। अतः एतानि वस्तूनि विना वयं जीवितुं न शक्नुमः। वायुः, जलं, मृत्तिका, वनानि, नद्यः। परन्तु एतानि वस्तूनि अस्माकं जीवने महत्त्वपूर्णवस्तूनां सूच्यां कदापि न भविष्यन्ति। तद्विना च वयं जीवितुं न शक्नुमः। तदर्थं वयं दुःखं भोक्तुं गच्छामः। अतः च आशासे यत् भवन्तः जागरिताः सन्ति, तथा च भवन्तः इदानीं न्यूनातिन्यूनं जागरिष्यन्ति यत् वयम् एकं विकासं कुर्मः यत्र वायुः अपि शुद्धः अस्ति, जलम् अपि शुद्धं, मृत्तिका अपि शुद्धा अस्ति, वनानि अप्रतिहतानि भवन्ति, माता प्रकृतिः अप्रतिहता भवति, अस्माकं जीवनं च अप्रतिहतं भवतु, अस्माकम् अस्तित्वम् अक्षुण्णं भवतु, तथा च वायुमण्डलपरिवर्तनं सामान्यस्य मानवस्य अस्तित्वस्य एव प्रभावं करोति, तथा च वस्तुतः तत् पर्त्सनं करोति। अस्तित्वदण्डोद्यमम् इति जनाः यत् वदन्ति, वायुमण्डलपरिवर्तनम् अस्तित्वस्य भर्त्सनं भवति। अस्माभिः अधुना एव कार्यं कर्तव्यम्। तथा च IPCC अस्मान् वदति यत् अस्माकं कार्याणि प्रबलानि तत्कालिकानि च भवेयुः। प्रबलं सद्यः कर्म भवेत्। अस्माभिः अधुना एव कार्यं कर्तव्यम्। अस्तु, मम विश्वासः अस्ति यत् यदा भवान् अवगच्छति यत् भवन्तः च अहं च वायुमण्डलपरिवर्तनाय योगदानं दत्तवन्तः, वायुमण्डलपरिवर्तनं च एतावत् दूषितम् इतीदं यत् निश्चितरूपेण सद्भावना नास्ति। एतत् व्याख्यानं स्पोकन् ट्युटोरियल् टीम् IIT बाम्बे इत्यनेन अनुवादितं, डब् च कृतम् अस्ति। धन्यवादाः।